नमस्काराः सुहृदः। सिद्धान्तकौमुद्याः तिङन्तप्रकरणे अद्य अस्माभिः चतुर्थः पाठः प्रारभ्यते। विगते दिवसे तृतीये पाठे परस्मैपदव्यवस्था आत्मनेपदव्यवस्था च निरूपिता। लः परस्मैपदम् इति सूत्रेण सामान्यतया लादेशानां सर्वेषां प्रत्ययानां तिवादीनां परस्मैपद संज्ञा विहिता। तदपवादभूतेन तङानावात्मनेपदम् इति सूत्रेण तादीनां नवानां शानच कानचोश्च आत्मनेपद संज्ञा विहिता। परिशेषात् अन्येषां तिवादीनां नवानां शतुः क्वसोश्च परस्मैपद संज्ञा भवति। अग्रे कस्मात् धातोः कदा परस्मैपद संज्ञकाः प्रत्ययाः लकारस्य स्थाने विधीयन्ते कदा च आत्मनेपद संज्ञकाः आदेशाः विधीयन्ते इति व्यवस्थां दर्शयितुं सूत्रत्रयं वर्तते। प्रथमं सूत्रमस्ति अनुदात्तङित आत्मनेपदम्। अस्मिन् सूत्रे अनुदात्तङितः इति पंचम्येकवचनम्, आत्मनेपदम् इति प्रथमैकवचनम्। अनुदात्तङितः इति पदे द्वन्द्वगर्भो बहुव्रीहिः वर्तते। यथा अनुदात्तश्च न च इति अनुदात्तङौ इतरेतरयोगद्वन्द्वः। अनुदात्तङौ इतौ यस्य स अनुदात्तङित्। द्वन्द्वान्ते श्रूयमाणतया इत् पदस्य द्वन्द्वघटकेन प्रत्येक शब्देन अन्वयो भवति। द्वन्द्वान्ते श्रूयमाणः इति शब्दः वर्तते, तस्य अन्वयः तेन वा अन्वयः द्वन्द्वघटकस्य अनुदात्त इति पदस्यापि अस्ति, किंच न इति पदस्यापि अस्ति। तथा च अनुदात्तेतः ङितश्च इत्यर्थो जायते। अतः सूत्रस्य वृत्तिः क्रियते अनुदात्तेतः उपदेशे यो ङित् तदन्ताच्च धातोर् लस्य स्थाने आत्मनेपदं स्यात्। अनुदात्तेतः अयम् अर्थस्तु उक्त एव, किन्तु ङितः इत्यनेन सह उपदेशे इति पदस्य सम्बन्धोऽपि कृतः। उपदेशे जनुनासिक इति सूत्रात् मण्डूकप्लुत्या अत्र उपदेशे इति पदम् अनुवर्तते। तस्य केवलं ङित् इत्यनेन सह सम्बन्धः वर्तते। उपदेशे यो ङित्। अनुदात्तेत् इत्यनेन सह उपदेशे इति पदस्य सम्बन्धो नास्ति। यतोहि अनुदात्तस्य इत् संज्ञा उपदेशे एव भवति, अतः तत्र कोऽपि व्यभिचारो नास्ति। ये धातवः अनुदात्तेतः सन्ति
ते उपदेशे एव सन्ति। अतः तत्र उपदेशे इति विशेषणस्य आवश्यकता नास्ति। ङित् इत्यनेन सह अस्ति। उपदेशे यो ङित्। किंच भूवादयो धातवः इति सूत्रात् अत्र धातवः इति पदम् अपि विभक्ति विपरिणाम पूर्वकम् अनुवर्तते। तत्र सूत्रे धातवः इति प्रथमा बहुवचनं वर्तते, किन्तु अत्र अनुवृत्तेः अनन्तरं विपरिणामः क्रियते विभक्तेः वचनस्य च। धातवः इत्यस्य स्थाने धातोः एवं संबंधः क्रियते। उपदेशे यो ङित् तदन्तो यो धातुः तस्मात्। धातुः इति विशेष्यं, तस्य विशेषणं वर्तते ङित्। अतः ङित् शब्दे तदन्त विधिर्भवति, येन विधिस्तदन्तस्य विशेषणं तदन्तस्य संज्ञा स्यात्। अतः ङित् इत्यत्र तदन्त विधौ सति अर्थो जायते उपदेशे यो ङित् तदन्ताच्च धातोः। किं भवति? धातोर्विहितस्य लस्य स्थाने, लकारस्य स्थाने आत्मनेपदम् अर्थात आत्मनेपद संज्ञकाः तादयः आदेशाः भवन्ति। आत्मनेपद संज्ञकाः आदेशाः कुत्र भवन्ति, कदा भवन्ति? ये धातवः अनुदात्तेतः सन्ति तेभ्यः धातुभ्यः। उपदेशे यो ङित् तदन्तो यो धातुः तेभ्योऽपि धातुभ्यः विहितो यो लकारः तस्य लस्य स्थाने आत्मनेपद संज्ञकाः तादयः नवप्रत्ययाः शानच् कानचौ च इत्येते आदेशाः भवन्ति। आत्मनेपद बलात् लस्य इति लब्धम्, यतोहि आत्मनेपद संज्ञा कस्य वर्तते? लादेशस्य। लादेशानाम् एव तिवादीनां परस्मैपद संज्ञा तदपवाद रूपा आत्मनेपद संज्ञा अपि तादीनां नवानां शानच् कानचोश्च वर्तते। अतः आत्मनेपद शब्द बलात् लस्य इति लभ्यते। एवं च अस्य सूत्रस्य अर्थो संजातः, अर्थः संजातः अनुदात्तेतः। अस्य अन्वयः धातोः इत्यनेन सह। अनुदात्तेतः धातोः। उपदेशे यो ङित् तदन्ताच्च धातोः। अयम् अर्थः कथं लभ्यते इति निरूपितम् एव, व्याख्यातम् एव। उपदेशे इत्यनुवृत्तिरस्ति। धातवः इत्यस्य अनुवृत्त्यनन्तरं विभक्ति विपरिणामेन धातोः इति लभ्यते। तस्य विशेषणतया ङित् शब्दे तदन्त विधिर्भवति एवं च अर्थो जायते उपदेशे यो ङित् तदन्ताच्च धातोः लस्य स्थाने आत्मनेपदम् अर्थात आत्मनेपद संज्ञकाः आदेशाः भवन्ति। अवगतः अर्थः? अग्रे अग्रिम सूत्र व्याख्या कर्तव्या अथवा अत्र कापि जिज्ञासा वर्तते? वर्तते यदि कापि जिज्ञासा तर्हि प्रष्टव्या, अन्यथा अग्रे गच्छामः। अत्र विषयस्तु बहु वर्तते, परन्तु सर्वेषां तेषां विषयाणां व्याख्याने अति गौरवं स्यात्। अतः अग्रे उच्यते स्वरित इतः कर्तृभिप्राये क्रियाफले। अस्मिन् सूत्रे स्वरित इतः इति एकं पदं, पंचम्येकवचनान्तं, कर्तृभिप्राये इति सप्तम्येकवचनान्तं द्वितीयं पदं,
क्रियाफले इति सप्तम्येकवचनान्तं तृतीयं पदं त्रीणि पदानि वर्तन्ते। अनुदात्तङ्गिता आत्मनेपदम् इति सूत्रात् आत्मनेपदम् अनुवर्तनीयम्। अतः सूत्रस्य वृत्तिः संजायते स्वरिते तो ईतश्च धातोः आत्मनेपदं स्यात् कर्तृगामिनी क्रियाफले। कथम अयम् अर्थः संजायते इति चेत् यथा अनुदात्तङ्गितः इत्यत्र समासो विहितः तथैव स्वरितङ्गितः इत्यत्रापि ज्ञातव्यः। स्वरितश्च ञ च स्वरितञौ स्वरितञौ इतौ यस्य स स्वरितेत् तस्मात् स्वरितेतः इत शब्दस्य प्रत्येकम् अन्वयः स्वरित शब्देन सहापि ञ शब्देन सहापि एवं च स्वरितइतः इत्यस्य अर्थः स्वरितेतः नीतश्च धातु धातु इति कथम लभ्यते इति पूर्व सूत्रे व्याख्यातम्। यो धातुः स्वरितेत् यश्च धातुः ञित् तस्मात् धातोः अपि लस्य स्थाने आत्मनेपदं भवति। परन्तु अत्र समयः वर्तते। कः समयः वर्तते? आत्मनेपदं तदा भवति यदा क्रियाफलं कर्तृभिप्रायं स्यात् तदैव नान्यथा। कर्तृभिप्रायम् इत्यस्य को अर्थः? कर्तारम् अभिप्रैति इति कर्तृभिप्रायम्। कर्तारम् इति कर्मणि उपपदे सति अभिपूर्वक प्रपूर्वक इण धातोः कर्मण्यन् इति सूत्रेण कर्तरि अर्थे अण प्रत्ययो भवति। अणहणित्वात् धातोः इकारस्य वृद्धौ ऐकारे इकारस्य वृद्धिः ऐकारः तस्य आयादेशे आय इति रूपं जायते। अभिप्र अनयोः उपसर्गयोः योगे अभिप्र आय सवर्ण दीर्घे अभिप्राय इति रूपं सिद्ध्यति। नपुंसकैकवचने अभिप्रायम् क्रियाफलम् इत्यस्य विशेषणम्। क्रियाफले कर्तृभिप्राये सति कर्तृभिप्रायम् इत्यस्य विग्रहः व्युत्पत्तिस्तु कृता परन्तु अस्य शब्दस्य अर्थः कः संजातः? क्रियाफलं कर्तारम् अभिप्रैति अर्थात गच्छति प्राप्नोति। अभिपूर्वकः प्रपूर्वकः इण धातुः अत्र गत्यर्थे वर्तते प्राप्तौ वर्तते। कर्तारम् अभिप्रैति अर्थात गच्छति अथवा प्राप्नोति। यत् क्रियाफलं तत् क्रियाफलं कर्तृभिप्रायम्। अतः कर्तृभिप्रायम् इत्यस्य अर्थः संजातः कर्तृगामी। सूत्रे सप्तमी वर्तते कर्तृभिप्राये। अतः कर्तृभिप्राये इत्यस्य अर्थः कर्तृगामिनी क्रियाफले। यत्र क्रियायाः फलं कर्तारं गच्छति कर्ता एव क्रियाफलम् अनुभवति तत्रैव स्वरितेतः नीतश्च धातोः लस्य स्थाने आत्मनेपदं भवति नान्यत्र। अन्यत्र अर्थात यत्र क्रियाफलं कर्तृगामी न भवति किंतु परगामी भवति। कर्तुः अपेक्षया यः अन्यः कश्चित् सः क्रियाफलम् अनुभवति यत्र तत्र स्वरितेतः इतश्च धातोः आत्मनेपदं न भवति किंतु परस्मैपदं भवति। अग्रिमेण सूत्रेण
परस्मैपदस्य व्यवस्था कृता विद्यते। अस्य सूत्रस्य अर्थः अवगतः सम्यक्तया। तस्मात् स्वरितेतः ङितश्च धातोः लस्य स्थाने आत्मनेपदं भवति यत्र क्रियाफलं कर्तारम् अनुगच्छति। अर्थात क्रियाफलं कर्तृगामी भवति। कर्तृगामिनी क्रियाफले आत्मनेपदं भवति। अन्यत्र परस्मैपदम् एव अग्रिमेण सूत्रेण। यह आत्मार्थं पचति सः पचते, यश्च परार्थं पचति सः पचति। आत्मार्थं पचते, परार्थं पचति। आत्मार्थं यजते, यजमानः यजते, होता यजति। होता परार्थम यजमानार्थम यजति, यजमानः स्वार्थम यजते। उदाहरणेन अर्थः स्पष्टीकृतः स्यात्। अर्थः स्पष्टः संजातः। यत्र कर्ता क्रियाफलं लभते तत्र स्वरितेतः ङितश्च धातोः आत्मनेपदम्, अन्यत्र परगामिनी क्रियाफले परस्मैपदं भवति। केन भवति परस्मैपदम्? उच्यते शेषात् कर्तरि परस्मैपदम्। त्रिपदं सूत्रं। शेषात् पंचम्येकवचनं, कर्तरि सप्तम्येकवचनं, परस्मैपदं प्रथमैकवचनं। शेषात्, शेषः कः? पूर्वाभ्यां सूत्राभ्यां आत्मनेपद निमित्तानि यानि उक्तानि, तेभ्यः निमित्तेभ्यः अन्यः शेषः। उक्तात् अन्यः शेषः। तर्हि अत्र उक्तः कः? पूर्वाभ्यां सूत्राभ्यां उक्तः अर्थः अनुदात्तेत् ङित् स्वरितेत् ङित् एतेभ्यः भिन्नो यो धातुः। कुत्रचित् एकवचने प्रयुज्यते, कुत्रचित् बहुवचने भी प्रयुज्यते। उभयोः प्रयोगे दोषो सर्वथा नास्ति। जातौ एकवचनम्, अन्यथा व्यक्ति विवक्षायां बहुवचनं भवति। धातुः इत्युच्यते, धातोः इत्युच्यते तदपि युक्तम्, अधातुभ्यः इत्युच्यते तदपि अयुक्तं नास्ति। शेषः अर्थात आत्मनेपद निमित्तहीनः यो धातुः। अतएव सूत्रस्य अर्थः क्रियते आत्मनेपद निमित्तहीनात् धातोः कर्तरि परस्मैपदं स्यात्। अत्र सूत्रे कर्तरि इति विशेषः अस्ति। पूर्वयोः सूत्रयोः नासीत्, अत्र सूत्रे वर्तते। परस्मैपदं कदा भवति? कर्तरि एव। लकाराः कर्तरि भवन्ति, कर्मणि भवन्ति, भावे च भवन्ति। यदा लकाराः कर्तरि अर्थे भवन्ति तदा कर्तरि, कर्तरि अर्थे विहितानां लकाराणां स्थाने परस्मैपद संज्ञकाः आदेशाः भवन्ति। भावे कर्मणि च परस्मैपदं न भवति। तत्र तु आत्मनेपदं विहितम् अस्ति भावकर्मणोः इति सूत्रेण। तो आत्मनेपद निमित्तहीना ये धातवः अर्थात अनुदात्तेत् भिन्नाः, ङिद् भिन्नाः, स्वरितेत् भिन्नाः, ङिद् भिन्नाश्च ये धातवः सन्ति। तेभ्यः धातुभ्यः यदा कर्तरि अर्थे लकारो विधीयते तदा तस्य लकारस्य स्थाने परस्मैपद संज्ञकाः तिवादयः नव आदेशाः शता वसुश्च हेतौ अपि आदेशौ भवतः।
स्वरितेद्भ्योऽपि हीन्द्भ्योऽपि परस्मैपदं भवति लस्य स्थाने यदा तत्र क्रियाफलं परगामी भवति। परगामिनी क्रियाफले स्वरितेतोऽपि हीन्द्भ्योऽपि धातुभ्यो विहितस्य लस्य स्थाने परस्मैपदसंज्ञकाः आदेशाः भवन्ति। एवं प्रकारेण एभिः त्रिभिः सूत्रैः कुत्र परस्मैपदं कुत्र आत्मनेपदम् इति व्यवस्था विहिता। अर्थः सम्यक्तया ज्ञायते। परस्मैपदात्मनेपद व्यवस्थायां बोधितायाम् अग्रे वक्तव्यं यत् कदा कः पुरुषः भवति। तदर्थं प्रथमं पुरुषसंज्ञा विधातव्या। सा पुरुषसंज्ञा विधीयते अनेन सूत्रेण तिङस्त्रीणि त्रीणि प्रथम मध्यमोत्तमाः। अनेन सूत्रेण प्रथम संज्ञा मध्यम संज्ञा उत्तम संज्ञा च विधीयते। अस्माभिः प्रथम पुरुषः मध्यम पुरुषः उत्तम पुरुषः इत्येवं रूपेण व्यवहारः क्रियते, परन्तु अत्र पुरुष शब्द प्रयोगो नास्ति। पूर्वाचार्य प्रसिद्धेः पुरुष शब्द प्रयोगो विधीयते। प्रथम पुरुषः उत्तम मध्यम पुरुषः उत्तम पुरुषः इति यः प्रयोगः सः पूर्वाचार्य प्रसिद्धेः वर्तते। अत्र तु प्रथम मध्यम उत्तम इत्येताः तिस्रः संज्ञाः अनेन सूत्रेण विहिताः। तिङः त्रीणि त्रीणि वचनानि तिङ् प्रत्याहारेण सर्वे अष्टादश प्रत्ययाः गृह्यन्ते। ते तस् झि इति त्रीणि वचनानि। त्रयाणां प्रत्ययानाम् एकः त्रिकः। सिप् थस् थ इति त्रयाणाम् एकः त्रिकः। मिप् वस् मस् अयं त्रयाणां प्रत्ययानाम् एकः त्रिकः। एवमेव त आतां झ इति एकः त्रिकः। थास् आथां ध्वम् इति द्वितीयः त्रिकः। इड् वहि महिङ् इति तृतीयः त्रिकः। एकस्मिन् पदे परस्मैपदे वा आत्मनेपदे वा त्रयः त्रिकाः सन्ति। नवप्रत्ययाः सन्ति। तेषु त्रयाणां प्रत्ययानां एकैकः त्रिकः वर्तते। एवं च परस्मैपदे त्रयः त्रिकाः सन्ति। आत्मनेपदे च त्रयः त्रिकाः सन्ति। परस्मैपदे ये त्रयः त्रिकाः सन्ति तेषां क्रमशः एकैकस्य त्रिकस्य प्रथम संज्ञा मध्यम संज्ञा उत्तम संज्ञा च विधीयते अनेन सूत्रेण। यथा परस्मैपदे तिप्तस्झि इति प्रथमः त्रिकः, अस्य त्रिकस्य प्रथम संज्ञा प्रथम पुरुष संज्ञा इति वक्तुं शक्यते। द्वितीयस्य त्रिकस्य सिप्थस्थ इत्यस्य मध्यम पुरुष संज्ञा। तृतीयस्य त्रिकस्य मिप् वस् मस् इत्यस्य उत्तम पुरुष संज्ञा वर्तते। एवमेव आत्मनेपदेपि अत्रापि त्रयः त्रिकाः सन्ति। प्रथमः त्रिकः त आतां झ अस्य प्रथम पुरुष संज्ञा। द्वितीयः त्रिकः थास् आथां ध्वम् अस्य मध्यम पुरुष संज्ञा। तृतीयः त्रिकः इड् वहि महिङ् अस्य उत्तम पुरुष संज्ञा। एवं च एकैकस्य त्रिकस्य एकैका संज्ञा अनेन सूत्रेण विहिता। तिङस्त्रीणि त्रीणि प्रथम मध्यमोत्तमाः। अतः अस्य सूत्रस्य वृत्तिः संजाता तिङः उभयोः पदयोः। लः परस्मैपदम् इति सूत्रात् परस्मैपदम् इत्यनुवृत्तं। तङानावात्मनेपदम् इति सूत्रात्
आत्मनेपदम् इत्यनुवृत्तम् अतश्च अर्थः संजातः उभयोः पदयोः विभक्ति विपरिणामेन तिङः तिङः उभयोः पदयोः परस्मैपदे अपि आत्मनेपदे अपि ये त्रयः त्रिकाः सन्ति परस्मैपदेपि त्रयः त्रिकाः आत्मनेपदेपि त्रयः त्रिकाः ते त्रिकाः क्रमात् एकशः एतत् संज्ञाः प्रथम पुरुष मध्यम पुरुष उत्तम पुरुष संज्ञकाः भवन्ति। संजातः अर्थः तिवादीनाम् एकैकस्य त्रिकस्य क्रमशः प्रथम पुरुष संज्ञा ततः द्वितीयस्य त्रिकस्य मध्यम पुरुष संज्ञा तृतीयस्य त्रिकस्य उत्तम पुरुष संज्ञा एवं आत्मनेपदेपि प्रथम त्रिकस्य प्रथम पुरुष संज्ञा द्वितीय त्रिकस्य मध्यम पुरुष संज्ञा तृतीय त्रिकस्य उत्तम पुरुष संज्ञा भवति। आसु संज्ञासु उक्तासु अनन्तरं प्रत्येकस्मिन् त्रिके त्रीणि वचनानि सन्ति त्रयः प्रत्ययाः सन्ति तेषु प्रत्येकं क्रमशः एकवचन द्विवचन बहुवचन संज्ञाः विधीयन्ते। अनेन सूत्रेण तान् एकवचन द्विवचन बहुवचनान् एकशः तानि एकवचन द्विवचन बहुवचनानि एकशः अत्रापि त्रीणि पदानि वर्तन्ते तानि इत्यनेन तच्छब्देन उक्तस्य परामर्शो भवति। उक्तः अर्थः कः प्रथमादि संज्ञाः अतः तानि इत्यस्य अर्थः लब्ध प्रथमादि संज्ञानि प्रथमादि संज्ञाः लब्धाः यैः तानि लब्ध प्रथमादि संज्ञानि तिङस्त्रीणि त्रीणि प्रथमादि संज्ञानि कैः लब्धानि तिङः त्रिकैः एकस्मिन् त्रिके त्रीणि वचनानि सन्ति त्रयः प्रत्ययाः सन्ति तो प्रत्येकेन त्रिकेण प्रथमादि संज्ञा क्रमशः लब्धा अस्ति अतः तानि इत्यस्य अर्थः अस्ति लब्ध प्रथमादि संज्ञानि तानि कानि सन्ति तिङः त्रीणि त्रीणि वचनानि येषां प्रथमादि संज्ञा पूर्वेण सूत्रेण कृता ते तिङः प्रत्येकं ये त्रिकाः त्रिकान्तरगतानि वचनानि सन्ति त्रिकान्तरगताः प्रत्ययाः सन्ति तेषां प्रत्ययानां किंबा तेषां वचनानां प्रत्येकम् एकशः त्रिषु वचनेषु क्रमेण एकस्य द्वितीयस्य तृतीयस्य च एकवचनादि संज्ञानि स्युः। एकवचन संज्ञा द्विवचन संज्ञा बहुवचन संज्ञा भवति। यथा प्रथमः त्रिकः यस्य प्रथम पुरुष संज्ञा कृता स अस्ति तिप् तस् झि तत्र तिप् इति एकवचनं तस् इति द्विवचनं झि इति बहुवचनम् एवं सिप् एकवचनं थस् द्विवचनं थ बहुवचनं मिप् एकवचनं वस् द्विवचनं मस् बहुवचनं त एकवचनं आतां द्विवचनं झ बहुवचनं थास् एकवचनं आथां द्विवचनं ध्वं बहुवचनं इड् इट् एकवचनं वहि द्विवचनं महिं बहुवचनम् एवं च अष्टादशसु सर्वेषु प्रत्ययेषु एकैकस्य प्रत्ययस्य क्रमशः एकवचन द्विवचन बहुवचन संज्ञाः कृताः अनेन सूत्रेण। अष्टादशसु प्रत्ययेषु द्वे पदे परस्मैपदम् आत्मनेपदम् प्रत्येकस्मिन् पदे नव प्रत्ययाः सन्ति तत्र त्रयाणां प्रत्ययानां
एकः त्रिकः वर्तते तेषु त्रिकान्तर्गतेषु प्रत्ययेषु त्रिषु त्रिषु प्रत्ययेषु एकैकस्य क्रमशः एकवचन द्विवचन बहुवचन संज्ञा विहिता अनेन सूत्रेण। एवं च टिप् परस्मैपदस्य प्रथम पुरुषस्य एकवचनं तस् प्रथम पुरुष द्विवचनं परस्मैपद प्रथम पुरुष द्विवचनं झी प्रथम पुरुष बहुवचनं सिप परस्मैपद मध्यम पुरुष थस परस्मैपद मध्यम पुरुष द्विवचनं थ बहुवचनं निप पद उत्तम पुरुष एकवचनं बस उत्तम पुरुष द्विवचनं मस बहुवचनम एवं आत्मनेपदे तो आत्मनेपद एक वचन आताम झ बहुवचनम थास आथम ध्वम बहुवचनम इट वही महिं बहुवचनम इति एकैकस्य तिस्रः संज्ञाः संजाताः। एकैकस्य प्रत्ययस्य तिस्रः संज्ञा सन्ति। इदानीं परस्मैपद व्यवस्था आत्मनेपद व्यवस्था तु उक्ता पूर्वम्। इदानीम् एतद् वक्तव्यं यत् कदा परस्मैपदस्य वा आत्मनेपदस्य वा प्रथम पुरुषः भवति, कदा मध्यम पुरुषः भवति, कदा वा उत्तम पुरुषः भवति। वचन व्यवस्था तो अस्माभिः पूर्वतः एव ज्ञायते। सुबन्त प्रकरणे अजन्त पुल्लिंग प्रकरणे एव पठितं। द्वैकयोर् द्विवचनैक वचने द्वित्व विवक्षायां द्विवचनं भवति, बहुत्व विवक्षायां बहुवचनं भवति, एकत्व विवक्षायां एकवचनं भवति, बहुषु बहुवचनं बहुत्व विवक्षायां बहुवचनं भवति। तो सैव व्यवस्था अत्रापि प्रवर्तिष्यते। एकत्व विवक्षायाम् एकवचनं द्वित्व विवक्षायां द्विवचनं द्वैकयोर् द्विवचनैक वचने इति सूत्रेण बहुत्व विवक्षायां बहुवचनं भविष्यति। परन्तु पुरुष व्यवस्था इदानीं कर्तुम् अवशिष्टा वर्तते। तां व्यवस्थां दर्शयितुम् अग्रे सूत्राणि सन्ति। कति सूत्राणि सन्ति? 4 सूत्राणि सन्ति। द्वाभ्यां सूत्राभ्यां मध्यम पुरुष व्यवस्था दर्शिता, एकेन उत्तम पुरुष व्यवस्था, अन्तिमेन च प्रथम पुरुष व्यवस्था दर्शिता। तत्र प्रथमं मध्यम पुरुष व्यवस्थां दर्शयितुं सूत्रमस्ति। युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमा। युष्मदि सप्तम्येकवचनं, उपपदे सप्तम्येकवचनं, समानाधिकरणे सप्तम्येकवचनं, स्थानिनि सप्तम्येकवचनं, अपि अव्ययं मध्यमः प्रथमैकवचनं। युष्मदि उपपदे समानाधिकरणे स्थानिनि अपि मध्यमः स्यात्। मध्यम पुरुष व्यवस्था अनेन सूत्रेण क्रियते। धातोर्विहितस्य लस्य स्थाने मध्यम पुरुष संज्ञकाः प्रत्ययाः आदेशाः भवन्ति।
कदा भवन्ति यदा वाक्ये युष्मत् शब्दः प्रयुज्यते न वा प्रयुज्यते किंतु यदि तदर्थः अवगम्यते। वक्त्रा युष्मत् शब्दस्य प्रयोगे अकृते अपि यदि तदर्थः श्रोत्रा अवगम्यते तर्हि भवति मध्यमः। पुनश्च कदा भवति मध्यमः यदा स युष्मत् शब्दः तस्यैव अर्थस्य वाचकः स्यात् यस्मिन् अर्थे लकारः विहितः अस्ति। लकारः यदि कर्तरि अर्थे विहितः अस्ति तर्हि तस्यैव कर्तुः अर्थस्य वाचकः युष्मत् शब्दः वर्तते। तदा लस्य स्थाने मध्यम पुरुष संज्ञकाः प्रत्ययाः भवन्ति। लकारः यदा कर्मणि अर्थे विहितो वर्तते तदा तस्यैव कर्मणः वाचकः यदि युष्मत् शब्दः अस्ति तदा लकारस्य स्थाने मध्यम पुरुष संज्ञकः आदेशो भवति। भावे तु पूर्वमेव उक्तं यत् केवलं साधुत्वार्थं प्रथम पुरुषैक वचनम एव भवति, नान्यद वचनम नापि अन्यः पुरुषः। अतः अस्य सूत्रस्य अर्थः संजातः तिङ् वाच्य कारक वाचिनी युष्मदि उपपदे अप्रयुज्यमाने प्रयुज्यमाने च मध्यमः स्यात्। धातुर्विहितस्य लस्य स्थाने इति स्वतः अवगन्तव्यं। पुनः पुनः वचनस्य आवश्यकता नास्ति। धातुर्विहितस्य लस्य स्थाने मध्यमः भवति अर्थात मध्यम पुरुष संज्ञकः आदेशो भवति। कदा भवति तिङ् वाच्य कारक वाचिनि। अयम् अर्थः कुतः आयातः सूत्रे तु नास्ति। तिङ् वाच्य कारक वाचिनि इति पदे सूत्रे अस्ति समानाधिकरणे। अस्यैव पदस्य अर्थः तिङ् वाच्य कारक वाचिनि। समानाधिकरणम् इत्यस्य अर्थः कर्तव्यः। समानम् अर्थात एकम्, अधिकरणम् वाच्यं यस्य तत् समानाधिकरणम्। यस्य शब्दस्य येन शब्देन सह समानाधिकरण्यम् अस्ति, ऐकाधिकरण्यम् अस्ति, तौ शब्दौ समानाधिकरणौ भवतः। यथा तिङः तिङ् शब्दस्य अर्थः कर्ता, तस्मिन्नेव कर्तरि अर्थे प्रयुक्तः वर्तते युष्मत् शब्दः। तदा किं भवति तिङा सह युष्मत् शब्दस्य समानाधिकरण्यं भवति। युष्मदि समानाधिकरणे सति, समानाधिकरणे अर्थात एकार्थवाचके सति। केन शब्देन सह एकार्थवाचके सति तिङा, लस्य आदेशः तिङ् तेन तिङा। अत्र आचार्यैः उक्तं तिङ् पदं तिङः स्थानिनि लकारे लाक्षणिकम् एवम् अपि व्याख्यातम्। अतः लकारेण इत्यपि वक्तुं शक्यते। लकारेण सह समानाधिकरणे अर्थात एकार्थवाचके लकारस्य अर्थः युष्मदश्च अर्थः यत्र एकः एव एकम् एव कारकं भवति। लकारस्यापि अर्थः कर्तृकारकम्, युष्मदः अपि अर्थः कर्तृकारकम्। तदा द्वयोः समानाधिकरण्यं भवति। तद्वयोः समानाधिकरण्ये सति तिङा लकारेण वा युष्मदः समानाधिकरण्ये सति किं भवति धातोर्विहितस्य लस्य स्थाने आत्मने पदं भवति।
तत्र एतत् आवश्यकं नास्ति यत् युष्मच्छब्दः वाक्ये प्रयुज्यमानो भवेदेव। युष्मच्छब्दः वाक्ये प्रयुज्यमानः अस्ति अथवा नास्ति, तदर्थः यदि अवगम्यते तदा भवति मध्यम पुरुषः। राम पाहि, अस्मिन् वाक्ये युष्मत् शब्दस्य प्रयोगो नास्ति, परन्तु तदर्थस्तु अवगम्यते। हे राम त्वं मां पाहि, अयम् अर्थः अस्य वाक्यस्य। किन्तु प्रयुज्यते वक्त्रा राम पाहि, पाहि मां, राम पाहि मां। अत्र युष्मत् शब्दः प्रयुज्यमानो नास्ति, तथापि तदर्थावगमात् तिङा सह समानाधिकरण्यात् पाहि इत्यत्र लकारः कर्तरि अर्थे वर्तते। तस्यैव कर्तुः अर्थस्य बोधकः अप्रयुज्यमानोऽपि युष्मत् शब्दः वर्तते, त्वं पाहि इत्यर्थः। अतः पाहि इत्यत्र पा धातोः लोटि लकारे लकारस्य स्थाने मध्यम पुरुषैक वचन प्रयोगः कृतः, पाहि। यत्र युष्मत् शब्दः प्रयुक्तः अस्ति तत्रापि तु भवत्येव। हे राम त्वं मां पाहि, अत्र युष्मत् शब्दः प्रयुक्तः अस्ति, अत्रापि भवति मध्यम पुरुषः। हे राम पाहि, अत्र युष्मत् शब्दः प्रयुक्तो नास्ति, तत्रापि भवति मध्यम पुरुषः। अप्रयुज्यमाने योऽयम् अर्थः सः कथम् आयातः? स्थानिनि इति शब्दस्य अयम् अर्थः। स्थानिनि, स्थानं च प्रसंगः, यस्य प्रयोगः प्राप्तः किन्तु न प्रयुज्यते। स्थानम् अस्यास्ति इति स्थानी, स्थानी अर्थात् अप्रयुज्यमानः। प्रयोगस्तु आदेशस्य भवति, स्थानिनः प्रयोगो न भवति। शुद्ध्युपास्यः इत्यत्र आदेशः यकारः प्रयुज्यते, तस्य स्थानीयः इकारः स तु न प्रयुज्यते। परिष्कृते शब्दे वाक्ये वा ज्ञानार्थं पदच्छेदं कृत्वा संधि विच्छेदं कृत्वा तत्र भवतु प्रयोगो नाम, परन्तु यानि पदानि यानि वाक्यानि लोके प्रयुज्यन्ते तत्र स्थानिनः प्रयोगो न भवति। स्थानम् अर्थात् प्रसंगः, स्थानम् अस्यास्ति इति स्थानी यस्य प्रसंगः प्राप्तः तस्मिन् स्थानिनि, अतः स्थानिनि इत्यस्य अर्थः आयाति अप्रयुज्यमाने। किम् अप्रयुज्यमाने एव युष्मदि उपपदे भवति मध्यम पुरुषः उच्यते नहीं। अपि, अपि शब्देन प्रयुज्यमानेपि, अप्रयुज्यमानेपि भवति प्रयुज्यमानेपि भवति। कदा भवति? यदा युष्मदः तिङा सह समानाधिकरण्यं भवति, एकार्थवाचकत्वं भवति, तदा मध्यम पुरुष प्रयोगो भवति। अत्रैव विरम्यतां भवतु। अद्य एतावत् सूत्रपर्यन्तं व्याख्यानं जातं। युष्मद्युपदेशमानाधिकरणे स्थानिन्यपि मध्यमः। यदि एतत् सूत्र विषये कापि जिज्ञासा भवेत् तर्हि अद्यापि इदानीमपि प्रष्टुं शक्यते, अथवा यदि भवद्भिः श्वः प्रष्टुं इष्यते तर्हि श्वः अपि प्रष्टुम् अर्हन्ति भवन्तः। भवतु नाम अग्रे, इतः अग्रे प्रहासे च मन्योपपदे इत्यादीनि सूत्राणि अग्रिमे दिवसे व्याख्यास्यन्ते। अत्र विरामः भवतु। यथा पूर्वम् अपि निवेदितं, श्रोतारः यदि स्वकीयं कञ्चन परामर्शं दास्यति तर्हि तेषां स्वागतम् अस्ति। परामृश्य अनुगृह्णन्तु। ओम शान्तिः शान्तिः शान्तिः।